हरि ओम देहि सो हरि ओम हरि ओम हरि ओम हरि ओम देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। उपस्थिताः समेऽपि आचार्याः अस्मिन् गणे संयुक्ताः समेऽपि श्रोतारः आचार्याः। गतदिवसे दीपावली पर्वणः कारणात् कारक प्रकरणस्य पाठः नैव जातः। अद्यतः आरभ्य पुनः पूर्ववत् प्रत्येकस्मिन् सप्ताहे कारक प्रकरणस्य पाठः भविष्यतीति अहं सूचयामि। इदानीं यत् प्रकरणं प्रचलति तच्च प्रकरणमस्ति षष्ठीप्रकरणं। षष्ठीप्रकरणेऽपि कानिचित् सूत्राणि जातानि सन्ति, यानि च सूत्राणि अवशिष्टानि सन्ति तेषां सूत्राणां व्याख्यानं यथामति यथा अधीतदिशा च क्रियते। भवन्तः त्वरितमेव संयुक्ताः भवन्ति गणेऽस्मिन् मां श्रोतुमिति मत्कृते मोदस्य विषयः। अतः अहं भवतां समेषां हृदयेन साधुवादान् वितरामि, कार्तज्ञञ्च बिभर्मि। इदानीं विषयम् उपस्थापयामि। यच्च अनुशासनं विद्यते यस्मादनुशासनादारभ्य अद्य व्याख्यानं भविष्यति तच्च अनुशासनमस्ति अकेनोर्भविष्यत् आधमर्णयोः। अकेनोः भविष्यत् आधमर्णयोः इति सूत्रं पदद्वयात्मकं विद्यते। अकेनोः अकच इनच या अकच इनश्च इति अकेनौ तयोः अकेनोः भविष्यच्च आधमर्ण्यञ्च इति भविष्यदाधमर्ण्यौ तयोः भविष्यत् आधमर्णयोः। तत्र अनेन सूत्रेण षष्ठ्याः निषेधः भवति। कुत्र भवति, कस्मिन् काले भवति, कस्याञ्च परिस्थितौ भवति षष्ठ्याः निषेधः अनेन सूत्रेण तद् वृत्तौ कथयति दीक्षितः यद् भविष्यति अकस्य भविष्यत् अकस्य भविष्यत् आधमर्ण्यर्थिनश्च योगे षष्ठी न स्यात्। अर्थात भविष्यत् काले विहितः यह अक प्रत्ययः तर्हि अक प्रत्ययस्तु न भवति, किन्तु णबुल प्रत्ययः भवति। णबुल प्रत्ययः भविष्यत् काले भवति। अतः भविष्यत् अकस्य इत्यनेन भविष्यत् काल विहितः यः णबुल प्रत्ययः तस्य णबुल प्रत्ययस्य ग्रहणं कर्तव्यम्। अपि च अकेनोर्भविष्यत् आधमर्णयोः अपि च आधमर्ण्यं भविष्यत् अथ च उक्तम् आधमर्ण्य आधमर्ण अर्थे विहितः यः इनि प्रत्ययः तत्रापि षष्ठी विभक्तिः न भवति। तो तत्र आधमर्ण अर्थे विहितः यः इनि प्रत्ययः अकस्य भविष्यति काले विहितस्य अथ च इनस्तु भविष्यति अथ च आधमर्णे च विहितस्य प्रयोगे षष्ठी विभक्तिः न भवति इति सूत्रस्य तात्पर्यम्। तत्र यथा मया उक्तं यद् अक प्रत्ययः साक्षात् अक प्रत्ययः भविष्यत् काले न भवति,
किंतु तुमुनणबुलौ क्रियार्थायां क्रियायाम् इत्यनेन सूत्रेण यह णबुल प्रत्ययः सह णबुल प्रत्ययः भविष्यत् काले भवति अपि च काल सामान्ये भवति। तुमुनणबुलौ क्रियार्थायां क्रियायाम् इत्यनेन सूत्रेण विहितः यः णबुल प्रत्ययः सह णबुल प्रत्ययः भविष्यत् काले भवति। एवमेव आवश्यक आधमर्णयोर्णिनिः इत्यनेन सूत्रेण णिनि प्रत्ययः आवश्यके अर्थे भवति अथ च आधमर्णे अर्थे भवति। एवं रीत्या आवश्यक आधमर्णयोः णिनिः इति सूत्रेण विहितः यः णिनि प्रत्ययः तदणिनि प्रत्ययस्य प्रकृतिभूतः यः धातुः तयोः समभिव्याहारेण निष्पन्नं यत् सिद्धारूपक्रियावाचकं पदं तत्पदस्य यस्मिन् वाक्ये प्रयोगः भवति तत्र तत्पदार्थान्वयी यः कश्चन तत्र षष्ठी प्राप्ता सा च षष्ठी न भवति। एवमेव तुमुनणबुलौ क्रियार्थायां क्रियायाम् इत्यनेन सूत्रेण विहितः यः णबुल प्रत्ययः तेन णबुल प्रत्ययेन निष्पन्नं यत् सिद्धारूपक्रियावाचकं पदं तत्पद समभिव्याहारे तत्पद वाक्य प्रयोगे सति तस्य पदस्य यदा वाक्ये उच्चारणं भवति तदा तद णबुल प्रत्ययान्तार्थे या णबुल प्रत्ययान्ते अन्वितं यत् प्रातिपदिकम् अन्वितः यः प्रातिपदिकार्थः तदर्थवाचकात् प्रातिपदिकात् षष्ठी विभक्तिः प्राप्ता भवति सा च षष्ठी विभक्तिः अत्र न भवति यदि णबुल प्रत्ययान्तः वर्तते चेत् अथवा णिनि प्रत्ययान्तः वर्तते चेत्। तदेव दीक्षितेन कथयति यद् भविष्यत् अकस्य भविष्यद् आधमर्ण्यार्थिनश्च योगे षष्ठी न स्यात् इति। अत्र हि एकः प्रसंगः स च प्रसंगः इत्थमस्ति यद् अकेनोः इत्यत्रापि पदद्वयम् अक इत्येकम् इनश्च इति द्वितीयम्। पूर्वम् अक इत्यस्य उच्चारणं कृतं सूत्रकर्ता अनन्तरम् इन इत्यस्य च उच्चारणं कृतं सूत्रकर्ता अनन्तरञ्च भविष्यत् अथ च आधमर्ण्य इत्यस्य उच्चारणं कृतं वर्तते। यद् यत्र यथा संख्यं स्यात् तदा का आपत्तिः अथ च यदा अस्मिन् सूत्रे यथा संख्यं भविष्यति तदा सूत्रस्य स्वरूपम् अथवा सूत्रस्य अर्थः कः भवितुमर्हति इति यदा विचारयामि तदा इदमेव आगच्छति यद् अकेनोः इत्यस्य पदस्य भविष्यत् आधमर्ण्याभ्यां पदाभ्यां यदा यथासंख्येन अन्वयः क्रियते तदा भविष्यत् काले विहितः यः अकप्रत्ययः नबुल प्रत्ययः तदस्थानीयः अकप्रत्ययः तद प्रत्यय निष्पन्नं यत् सिद्धारूपक्रियावाचकं पदं तत्पद प्रयोगे एव षष्ठ्याः निषेधः भविष्यति। एवमेव इनि प्रत्ययः आधमरणे अर्थे इनि प्रत्ययः यः विहितः आधमरण्यार्थक इनि प्रत्ययान्त योगे एव षष्ठ्याः निषेधः भविष्यति यदि यथा संख्येन अन्वयः क्रियते तदा। एवं सति किं भविष्यति यद् ब्रजंगामी इत्यत्र षष्ठ्याः निषेधः न भविष्यति। यतोहि ब्रजंगामी इत्यस्मिन् पदे गम धातोः इनि प्रत्ययः
आधमरणे अर्थे नास्ति। गामी इत्यत्र णिनि प्रत्ययः आवश्यके अर्थे अस्ति। यतोहि णिनि प्रत्यय विधायकं यद सूत्रं विद्यते, णिनि प्रत्यय विधायकं यद अनुशासनं विद्यते, आवश्यक आधमरणयोः णिनिः इति अनेन अनुशासनेन आवश्यके अर्थे णिनिः विधीयते, अथ च आधमरणे अर्थे णिनिः विधीयते। ब्रजम गामी इत्यस्मिन् पदे आधमरणे अर्थे णिनि प्रत्ययः नास्ति, किन्तु आवश्यके अर्थे णिनि प्रत्ययः विद्यते। सतम दायी इत्यत्र हि दायी इति पदे सतम दायी इति तत्र आधमरणे अर्थे णिनि प्रत्ययः। यतोहि धारेरुत्तमरणः इति सूत्रस्य व्याख्यानं यदा ग्रन्थकर्तृभिः कृतं तदा कः अधमरणः भवति, कश्च उत्तमरणः भवति इति निर्णीतम्। एवं सति यः नियतकाले प्रत्यर्पणाय गृह्णाति सः भवति अधमरणः, यश्च ददाति सः भवति उत्तमरणः। एवं सति यत्र द्रव्ययोः आदानप्रदानव्यवहारः भवति, द्रव्यस्य यत्र आदानप्रदानव्यवहारः तत्रैव उत्तमरण अधमरणयोः व्यवहारः अपि जायते। व्रजंगामी इत्यत्र नास्ति एवं भूतः कश्चन व्यवहारः, अतः व्रजंगामी इत्यत्र न हि णिनि प्रत्ययः आधमरणे किन्तु आवश्यके अर्थे। सतम दायी यतः विद्यते उत्तमरण आधमरणयोः विषयः, अतः सतम दायी इत्यत्र णिनि प्रत्ययः आधमरणे। यदि अस्मिन् सूत्रे अकेनोर्भविष्यत्याधमरणयोः इत्यस्मिन् सूत्रे यथा संख्यं स्यात् तदा सूत्रे अस्मिन् आवश्यक शब्दस्य उपादानं नास्ति। एवं सति अनागतकालिकः यः णिनि प्रत्ययः तदणिनि प्रत्ययान्तयोगे सति तदणिनि प्रत्ययान्तस्य वाक्ये प्रयोगे सति तु षष्ठ्याः निषेधः भविष्यति, किन्तु यत्र आवश्यके अर्थे णिनि प्रत्ययः विद्यते तत्र षष्ठ्याः निषेधः न स्यात्। एवं सति व्रजंगामी इत्यस्य स्थाने व्रजस्य गामी इति वाक्यं स्यात्। तन्मा भूत्, अतः तन्निवृत्त्यर्थम् अवश्यमेव इदं स्वीकर्तव्यं यदस्मिन् सूत्रे यथा संख्यं न भविष्यति, यथा संख्यं न भवति। यतोहि संख्यातानुदेशः स्वरितेन ही संख्यातानुदेशः भवति, स्वरितेन संख्यातानुदेशो भवति। यत्र संख्यातानुदेशस्य कृते स्वरितत्व प्रतिज्ञा वर्तते तत्रैव यः संख्यातानुदेशः। यत्र संख्यातानुदेशस्य अर्थात यथासंख्यमनुदेशः समानामिति शास्त्र प्रवृत्त्यर्थं यत्र स्वरितत्व प्रतिज्ञा नास्ति तत्र यथासंख्यमनुदेशः समानामिति परिभाषा सूत्रस्य प्रवृत्तिर्नैव जायते। यद्यपि स्थूलतया अस्याः यथासंख्यमनुदेशः समानामिति परिभाषा सूत्रस्य प्रवृत्तौ यदलिंगम उद्देश्य विधेययोः समसंख्याकत्वं तच्च समसंख्याकत्वं यद्यपि यत्र वर्तते तथापि लक्ष्यानुरोधात् अत्र संख्यातानुदेशस्य यथासंख्यमनुदेशः समानामिति सूत्रस्य प्रवृत्त्यर्थं स्वरतित्व प्रतिज्ञा न क्रियते लक्ष्यानुरोधात्। अन्यथा व्रजंगामी इत्यादि स्थले व्रजपदात् षष्ठी एव स्यात्, द्वितीया न स्यात्। अतः अस्मिन् सूत्रे यथा संख्यं न कर्तव्यम्। उदाहरणं ददाति ग्रन्थकारः यद् सतः पालकः अवतरति सतां सज्जनानां पालकः अवतरति इति वाक्यस्य अर्थः। तो सतः पालकः, अत्र पालकः इत्यत्र हि णबुल प्रत्ययः, पालकः इत्यत्र हि
णबुल प्रत्ययः एवं सति णबुल इत्यस्य स्थाने अकादेशे कृते इत्यादि प्रक्रिया कृते सति पालकः इति सिद्ध्यति। तत्र हि सत् पदार्थस्य अन्वयः। यदि यतः पालकः इत्यत्र हि सत् पदार्थस्य अन्वयः एवं सति अत्र षष्ठी प्राप्ता, किंतु प्राप्तायाः षष्ठ्याः निषेधः अत्र अनेन सूत्रेण भवति। अतः तत्र षष्ठी न भवति, किंतु द्वितीया एव। तो सतः पालकः अवतरति। सज्जन कर्मक पालन कर्तृकम अवतरणम वर्तमान कालिकम। अस्य वाक्यस्य बोधः सज्जन कर्मक पालन कर्तृकम अवतरणम। तत्र पालन कर्तृकम अवतरणम, तो सत्कर्मकम इति अत्र कर्मणि इत्यत्र षष्ठी प्राप्ता भवति। प्राप्तायाः षष्ठ्याः निषेधः अनेन सूत्रेण जायते। द्वितीयम् उदाहरणं ददाति व्रजंगामी सतम दायी इति। एकम् उदाहरणं दत्तं व्रजंगामी, द्वितीयम् उदाहरणं दत्तं णिनि प्रत्ययस्य। विचारयन्तु, चिन्तयन्तु। यदस्मिन् सूत्रे अक इन इति पदद्वयम्, अकपदेन णबुल इत्यस्य ग्रहणम्, इनि पदेन णिनि इत्यस्य ग्रहणम्। तर्हि णबुल प्रत्ययान्तस्य एकमेव उदाहरणं दत्तम्। णबुल प्रत्ययान्तस्य एकमेव उदाहरणं दत्तं ग्रन्थकर्ता सतः पालकः अवतरति इति। किन्तु णिनि प्रत्ययान्तस्य या णिनि प्रत्ययस्य उदाहरणद्वयं दत्तं। व्रजंगामी इत्येकम् उदाहरणं, सतम दायी इति द्वितीयम् उदाहरणं। कारणं किमस्ति? तो उदाहरणद्वय दानस्य इदमेव तात्पर्यम्। उदाहरणद्वय प्रदर्शनस्य ग्रन्थकारस्य इदमेव तात्पर्यम् यदत्र यथा संख्यं न भवति। यथा साक्षाद अस्यां वैयाकरण सिद्धांत कौमुद्यां दीक्षितेन नोच्चरितं यदस्मिन् सूत्रे यथा संख्यं भवति न वा, किन्तु यद उदाहरणं प्रदर्शितं णिनि प्रत्ययान्तस्य यद उदाहरणं दत्तं उदाहरणद्वयं, तेन उदाहरणद्वयेन इदं ध्वन्यते यदत्र यथा संख्यम अनुदेशः समानाम् अस्याः परिभाषायाः प्रवृत्तिः न भवति स्वरितत्व प्रतिज्ञा बलात्। तदरि व्रजंगामी इत्यत्र गम धातोः आवश्यके अर्थे आवश्यक आधमर्णयो णिनि इत्यनेन सूत्रेण णिनि प्रत्यये कृते सति गामी इति भवति। आवश्यकाधमर्णयो णिनि इदं सूत्रं भविष्यति गम्यादयः। एकम् इतः पूर्वं सूत्रमस्ति भविष्यति गम्यादयः। भविष्यति गम्यादयः इति सूत्रस्य अधिकारे वर्तते। भविष्यति गम्यादयः इति सूत्र इदम् अधिकारसूत्रम्। अस्य अधिकारसूत्रस्य अन्तर्भूतः अस्य सूत्रस्य यावत् पर्यन्तम् अधिकारः गच्छति तदन्तर्भूतमेव विद्यते सूत्रं विद्यते आवश्यकाधमर्णयो णिनिः। अतः आवश्यकाधमर्णयो णिनिः इत्यनेन सूत्रेण भविष्यत् काले अर्थद्वये च णिनि प्रत्ययः विधीयते। एकः अर्थः आवश्यकः, द्वितीयश्च अर्थः आधमर्ण्यम्। तत्र आवश्यकार्थस्य उदाहरणमस्ति व्रजंगामी। गमधातोः आवश्यके अर्थे णिनि प्रत्ययः अत्र कृतः वर्तते। अतः अत्र ही तो गामी इत्यत्र गोधात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते गोधात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते व्रजे। अतः अत्र कर्मणि षष्ठी प्राप्तायाः षष्ठ्याः निषेधः अनेन सूत्रेण भवति। एवं रीत्या अत्र द्वितीयैव जायते। अग्रिमम् उदाहरणं दत्तं सतम दायी इति।
अग्रिमम् उदाहरणं दत्तं किं सतम दायी। सतम दायी इत्यत्र हि दा धातोः णिनि प्रत्यये युगागमे च कृते सति दायी इति प्रयोगः भवति। दायी इत्यत्र आधमरणे अर्थे णिनिः। अतः एवं सति इनस्तु भविष्यति आधमरणे च, इनस्तु भविष्यति आधमरणे च विहितस्य प्रयोगे षष्ठी विभक्ति न भवति, किंतु अकस्य भविष्यत् काले विहितस्यैव षष्ठ्या निषेधः। अन्यत्र यदि णबुल प्रत्ययः भविष्यत् काले नास्ति चेत णबुल त्रिचौ इत्यनेन सूत्रेण वर्तमान काले यदि णबुल प्रत्ययः विद्यते चेत तदा कटस्य कारकः इत्यादि स्थले समासः भवत्येव। इत्यादि स्थले षष्ठी भवत्येव। घटस्य कारकः, कटस्य कारकः, ओदनस्य कारकः इत्यादयः प्रयोगाः इत्यादीनि वाक्यानि भवन्त्येव। तो सतन्दायी इति। अग्रिमं सूत्रं वर्तते कृत्यानां कर्तरिवा। कृत्यानां कर्तरिवा इति सूत्रस्य आवश्यकं पूर्वं किमस्ति तदहं कथयामि। यद् कर्तृकर्मणोः कृति अस्य सूत्रस्य कृत्यानां कर्तरिवा इति सूत्रस्य यानि उदाहरणानि सन्ति तेषाम् उदाहरणानां साधुत्वं, तेषां लक्ष्याणां साधुत्वं तु कर्तृकर्मणोः कृति इति सूत्रेणैव संभवति। एषु लक्ष्येषु कृत्यानां कर्तरिवा इत्यनेन सूत्रेण षष्ठी भवति, तत्र सर्वत्र कर्तृकर्मणोः कृति इति सूत्रेणैव षष्ठी संभवति। इदं सूत्रं किमर्थं? तर्हि इदं सूत्रं विकल्पेन षष्ठी विधायकम्। अर्थात कर्तृकर्मणोः कृति इत्यनेन सूत्रेण या षष्ठी भवति सा षष्ठी नित्या भवति। अनेन सूत्रेण षष्ठी तदेव स्थले विकल्पेन भवति। अतएव उक्तं यदि कर्तृकर्मणोः कृति इति नित्यं षष्ठी प्राप्ता कर्तरि विकल्प्यते। कर्तरि अस्मिन् सूत्रे कर्तरि इति पदमस्ति, अतः कर्तरि विकल्प्यते। कर्तरि यतो हि कर्तृकर्मणोः कृति इत्यनेन सूत्रेण यथा कर्तरि षष्ठी प्राप्ता भवति तथैव कर्मणि अपि षष्ठी प्राप्ता भवति, किंतु कर्मणि षष्ठ्याः विकल्पः न भवति। कर्मणि प्राप्ता या षष्ठी विभक्ति तस्याः विकल्पो न भवति। कर्तरि प्राप्ता या षष्ठी भवति तस्याः षष्ठी विभक्तेः विकल्पः भवति। अतः कर्तरि प्राप्ता या षष्ठी विभक्ति सा षष्ठी विकल्पेन भवति। तदेव कथितं दीक्षितेन षष्ठी वा स्यात्। उदाहरणं ददाति यद् मया मम हरिः सेव्यः। वा इत्यस्य प्रयोगः नावश्यकः, किन्तु इदं ध्वनयितुं वा शब्दस्य प्रयोगः अत्र कृतः। यद् विकल्पद्वयमस्ति, तृतीयान्तस्यापि प्रयोगः अथ च द्वितीयान्तस्यापि प्रयोगः। तो मया मम हरिः सेव्यः। मया मम हरिः सेव्यः इत्यत्र हि मया मम हरिः सेव्यः इत्यत्र हि शिवधातोः कर्मणि यत् प्रत्ययः। तो यदा कर्मणि यत् प्रत्ययः तदा कर्मणः उक्तः भवति। कर्मणि यत् प्रत्ययः, अतः शिवधात्वर्थ निरूपितं यत् शिवसेवायामिति शिवधात्वर्थ निरूपितं यत् कर्मत्वं क्रियाजन्य फलाश्रयत्वं। शिवधात्वर्थ निरूपिता या क्रिया तादृश क्रियाजन्यं यत् फलं तद् फलस्य अयः आश्रयः हरिः इति। अतः हरौ कर्मत्वं, किन्तु हरिनिष्ठं यद् कर्मत्वं तच्च कर्मत्वम् उक्तं यत् प्रत्ययेन। अतः उक्तत्वात् तत्र प्रथमा एव
उक्तत्वात् हरिः इत्यत्र प्रथमैव। इदानीं कर्तृत्वं विद्यते कर्तृत्वं विद्यते अस्मदर्थे। अस्मदर्थे कर्तृत्वं विद्यते मम मया इति। तत्र ही षष्ठी विभक्ति क्री धात्वर्थ क्रिया निरूपितं कर्तृत्वं विद्यते अस्मदर्थे। अतः कर्तृत्वात् तत्र षष्ठी विभक्ति प्राप्ता, किंतु विकल्पेन षष्ठी भवति। तो यदा षष्ठी विकल्पेन षष्ठी, तो यदा षष्ठी भवति तदा मम इति, यदा च षष्ठी न भवति तदा अत्र ही कर्तुः अनुक्तत्वात् तृतीया विभक्ति जायते, तो मया इति। तो मया मम सेव्यः हरिः। इदानीम् इदं विचारयति यदस्मिन् सूत्रे कर्त्यानां कर्तरीति इति सूत्रे कर्तरीति पदं दत्तम्, किंतु कर्तरीति पदस्य आवश्यकता का वर्तते? किमर्थं कर्तरीति पदं दत्तं वर्तते अस्मिन् सूत्रे? तर्हि विचारयन्तु। यथा मया उक्तं यद् कर्तरीति पदस्य इदमेव प्रयोजनं यद् कर्तरि एव षष्ठी विभक्तेः विकल्पः स्यात्, कर्मणि षष्ठी विभक्तेः विकल्पः न स्यात्। अर्थात इदं सूत्रं कर्तृकर्मणोः कृति इत्यनेन सूत्रेण प्राप्ता या षष्ठी विभक्तिः तस्याः षष्ठी विभक्तेः विकल्प विधानाय विकल्पेन विधानाय इदं सूत्रं रचितं भगवता पाणिनिना। कर्तृकर्मणोः कृतीति सूत्रं कुत्र षष्ठी करोति? तदा इदमेव स्मर्तव्यं यद् कृत प्रत्ययस्य या प्रकृतिः कृत प्रत्ययस्य प्रकृतिभूतो यो धातुः तद्धात्वर्था या क्रिया तादृश क्रिया निरूपितं यद कर्तृत्वं तत्क्रिया निरूपितं यत् कर्तृत्वं अथवा कर्मत्वं तस्मिन् कर्तरि कर्मणि षष्ठी विभक्तिः भवति कर्तृकर्मणोः कृति इत्यनेन सूत्रेण। तेन सूत्रेण प्राप्ता या षष्ठी तस्याः षष्ठी विभक्तेः विकल्पः अनेन सूत्रेण भवति। यतः कर्तृकर्मणोः कृति इत्यनेन सूत्रेण प्राप्ता या षष्ठी तस्याः षष्ठी विभक्तेः एव विकल्पं करोति अनेन सूत्रेण। अतः तत्र स्थलद्वयम् एकम स्थलं कर्तृस्थलं द्वितीयं च कर्मस्थलम्। अनेन सूत्रेण या षष्ठी अनेन सूत्रेण यस्याः षष्ठी विभक्तेः विकल्पः भवति तत्तु कर्तरि प्राप्ता या षष्ठी तस्याः षष्ठ्याः एव विकल्पः स्यात्। कर्मणि प्राप्ता या षष्ठी तस्याः षष्ठी विभक्तेः विकल्पः मा भूत तत्र नित्यैव षष्ठी स्यात्। एतदर्थमेव अस्मिन् सूत्रे कर्तरि इति पदम् उपात्तम्। परञ्च यदि प्रकारान्तरेण कर्मणि प्राप्ता या षष्ठी कर्तृकर्मणोः कृति इत्यनेन सूत्रेण कर्मणि प्राप्ता या षष्ठी तस्याः षष्ठी विभक्तेः यदि विकल्पः न स्यात् नित्यैव सा षष्ठी विभक्तिः स्यात्। यदि प्रकारान्तरेण अयम् उपायः आगच्छेत चेत् तदा अस्मिन् सूत्रे कर्तरीति पदस्य उपादानं नैव आवश्यकम्। तत्र कथं प्रकारान्तरेण सिद्ध्यति? कर्तरीति पदाभावेपि कर्मणि इत्यत्र षष्ठी विभक्तेः विकल्पः नैव भविष्यति। कथं सच प्रकारान्तरः कीदृशः इति तदहम् इदानीम् उत्पादयामि। तत्र भवन्तः जानन्त्येव यद् कर्तृकर्मणोः कृति इत्यस्मिन् सूत्रेपि
अनविहिताधिकारः विद्यते। अनविहिताधिकारांतर्गतम इदं सूत्रम कर्तृकर्मणोः कृति। अतः कर्तृकर्मणोः कृति इत्यनेन सूत्रेणापि यत्र अनविहितं कर्म विद्यते यत्र च अनविहितः कर्ता विद्यते अनविहिते कर्तरि कर्मणि एव षष्ठी तेन सूत्रेण भवति। भवन्तः जानन्त्येव यद् तयोरेव कृत्यर्थ खलर्थाः इति सूत्रदिशा तयोरेव तयोः पदेन भावकर्मणोः पूर्वं भावकर्मणोः इदं सूत्रम् एतदनन्तरं विद्यते तयोरेव कृत्यर्थ खलर्थाः। तो तयोः इत्यनेन पदेन भावकर्मणोः इत्यस्य ग्रहणं भवति। अतः कृत्य प्रत्ययानां खलर्थ प्रत्ययानां च भावकर्मणोरेव विधानं भवति। तर्हि केभ्यः धातुभ्यः भावे प्रत्ययाः केभ्यः धातुभ्यः कर्मणि प्रत्ययः इति यदा विचारयामि तदा स्पष्टमेव वर्तते यद् अकर्मकेभ्यः धातुभ्यः भावे प्रत्ययाः भवन्ति सकर्मकेभ्यः धातुभ्यः कर्मणि प्रत्ययाः भवन्ति। तत्र हि यत् कर्तृकर्मणोः कृति इत्यनेन सूत्रेण कर्मणि षष्ठी कुत्र भविष्यति? सकर्मक धातु समभिव्याहारे एव कर्मणि षष्ठी प्राप्ता भवितुमर्हति। कर्मणि षष्ठी सकर्मकेभ्यः धातुभ्यः या सकर्मक धातु समभिव्याहारे एव कर्मणि षष्ठी प्राप्ता भवितुं शक्नोति कर्तृकर्मणोः कृति इत्यनेन सूत्रेण। यतो यदि धातुः अकर्मकः तदा फलव्यापारयोः समानाधिकरण्यात् परत्वात् तत्र कर्तरि एव विभक्तिः भवति, न तु तत्र कर्मणि कर्मबोधकः प्रत्ययः आगच्छति। एवं सति यत्र कर्मवाच्यः वर्तते तत्र प्रत्ययेन कर्मणः उक्तत्वात् कर्तृकर्मणोः इत्यनेन कर्म षष्ठी विभक्तेः प्राप्तिरेव नास्ति। यतो हि अनविहिते कर्मणि एव षष्ठी भवति तेन सूत्रेण। तो यदा कर्मणि प्रत्ययः क्रियते यतो हि यह धातुः सकर्मकः तद्धातु समभिव्याहारे एव कर्मणि षष्ठी विभक्तिः प्राप्ता भवितुम् अर्हति। सकर्मकेभ्यः धातुभ्यः यदा प्रत्ययः क्रियते तदा कर्मणि प्रत्ययः भविष्यति। कर्मणि प्रत्यये सति तेन प्रत्ययेन कर्मणः उक्तत्वात् अनुक्तत्वाभावात् कर्तृकर्मणोः कृति इत्यनेन सूत्रेण षष्ठी विभक्तेः कर्मणि प्राप्तिरेव नास्ति। अगत्या कर्तरि एव षष्ठी प्राप्ता भविष्यति। तो अगत्या यत्र षष्ठी प्राप्ता भविष्यति तस्यैव विकल्पः संभवति। कर्मणि षष्ठी प्राप्ति अभावे तस्य विकल्पस्य संभावना एव नास्ति। तद विकल्प निवृत्त्यर्थं कर्तरीति कृत्यानां कर्तरि वा इत्यस्मिन् सूत्रे कर्तरि इति पदं नावश्यकम् इति पूर्वपक्षं मनसि निधाय उच्यते ग्रंथकारेण दीक्षितेन यद कर्तरीति किम्? गेयो माणवकः सामनां माणवकः सामनां गेयः गायतीति गेयः गेयः इत्यत्र गायतीति गेयः। तो माणवकः सामनां गेयः गेयः इति गै धातुः विद्यते गायतीति गेयः। तो गै धात्वर्थ क्रिया निरूपितं कर्तृत्वं माणवके विद्यते कर्मत्वंच सामन शब्दे विद्यते। माणवकः सामनां गेयः भवतु प्रत्ययस्य विचारः अनन्तरं करिष्यामि। धातुः विद्यते गै धातुः गायतीति प्रयोगः भवति क्रियावाचकं पदं। तत्र गै धात्वर्थ क्रिया निरूपितं कर्तृत्वं कुत्र विद्यते? माणवके।
गैधात्वर्थ क्रिया निरूपितं च कर्मत्वं वर्तते सामनपदार्थे। अर्थात व्यापाराश्रयः गैधातोः यः व्यापारः तस्य व्यापारस्य आश्रयः माणवकः। तादृश व्यापारजन्यं यत् फलं गानम् इत्यस्य कंठताल्वादि अभिघातः या कंठताल्वादि अभिघात जन्यः वर्णः इत्यादि तदेव गानम्। गानं किं भवति, गाने किं भवति, तो गाने इदमेव भवति, या गायने किं भवति, तो गायने इदमेव भवति यद कंठताल्वादि अभिघातेन वर्णानां लयेन उच्चारणं स्वरेण उच्चारणं भवति, इदमेव गानम्। इदानीम् एकं प्रसंगं स्मरामि। एकस्मिन् काले केनचित् कथितं यद गायनम् एव प्रयोगः भवति, गानम् इति प्रयोगः न भवति। गायनम् एव प्रयोगः साधुत्वं भजति, गानम् इति प्रयोगः साधुत्वं न भजति। तेषां स्मरणाय अहम् इदानीं कथयामि यद् महोदयाः गायनमपि भवति गानमपि भवति। कारणं चाणक्येन एकं पद्यमुक्तं द्वाभ्यां पठनं त्रिभिः गायनम् एकाकी तपः द्वाभ्यां पठनं त्रिभिः गायनं। तस्मिन्नेव पद्ये गानमपि आगतम्। इदानीं सम्पूर्णं पद्यं न स्मरामि। अतः गानमपि भवति गायनमपि भवति। तो गानम गायने वा किं भवति, कंठ लयेन स्वरेण च लय युक्त स्वरेण च कंठताल्वादि अभिघातेन वर्णानां वाक्यानां उच्चारणमेव गानम् अथवा गायनम्। एवं सति व्यापारः गैधात्वर्थः यः व्यापारः तस्य व्यापारस्य आश्रयः माणवकः। अथ च गैधात्वर्थ व्यापारजन्यं यत् फलं तस्य फलस्य आश्रयः सामन इति। अतः कर्मत्वं विद्यते सामन पदार्थे, कर्तृत्वं च विद्यते माणवक पदार्थे। अतो अत्र कर्तृकर्मणोः कृति इत्यनेन सूत्रेण षष्ठी विभक्ति प्राप्ता भवति। परञ्च गेयः इति पदे गायतीति गेयः इति विग्रहे सति यत् प्रत्ययः गेयः इत्यत्र हि यत् प्रत्ययः विद्यते। यत् प्रत्ययः केन सूत्रेण, तो इदानीं स्वयमेव ग्रन्थकारः कथयति यद् भव्य गेय इति कर्तरि तद् विधानात् अनविहितं कर्म। यदि यत् प्रत्ययः कर्मणि अपि भवति, यत् प्रत्ययः कर्तरि अपि भवति। तो यदा कर्मणि यत् प्रत्ययः तदा तेन यत् प्रत्ययेन कर्मणः तद्धात्वर्थनिष्ठं यत् कर्म तस्य कर्मणः उक्तत्वात् अनविहितत्वाभावाच्च यदा अविहितं जातं कर्म तेन यत् प्रत्ययेन यदा अविहितं जातं कर्म तदा अनविहितं नास्ति। अनविहितत्वाभावात् तत्र कर्मणि षष्ठी प्राप्ता एव नास्ति। एवं सति अतः कर्म प्रत्ययस्थलस्य कृते निषेधस्य आवश्यकता नास्ति। तत्र तु षष्ठी विभक्तेः प्राप्तिः स्वतः एव न विद्यते। परञ्च यत्र कर्तरि प्रत्ययः जातः, यत्र हि प्रत्ययः कर्तरि प्रत्ययः जातः, इदमपि विलक्षणमेव यद् धातुः सकर्मकः यत् प्रत्ययः कर्तरि जातः। तो एवं सति तो यदा गै धातोः कर्तरि यत् प्रत्ययः कृते सति गेयः इति निष्पद्यते तदा कर्मणः उक्तत्वं न भवति। तो कर्मणः अनुक्तत्वात् कर्तृकर्मणोः कृति इत्यस्य सूत्रस्य प्राप्तिर्विद्यते। षष्ठ्याः विकल्पः भविष्यति तन्माभूत एतदर्थमेव
कृत्यानां कर्तरिव इत्यस्मिन् सूत्रे कर्तरिति ग्रहणं कर्तरिति पदम् उपात्तं यद कर्तरि एव षष्ठी विभक्तेः विकल्पः स्यात् कर्मणि षष्ठी विभक्तेः विकल्पः मा भूत् एतदर्थम् अवश्यमेव कर्तरि पदं स्वीकर्तव्यम् तदेव उपपादितम् उपपादयति वा माणवकः सामनां गेयः इति भव्य गेय इति कर्तरि तद विधानात् अनविहितं कर्म अतः अत्र षष्ठी विभक्तेः प्राप्तिरस्ति तन् षष्ठी विभक्तेः प्राप्तिरस्ति भवत्येव षष्ठी विभक्तिः यदि सूत्रे अस्मिन् कर्तरि इति पदं न स्यात् तदा साम्नाम् इति षष्ठ्यन्तस्य स्थाने साम्नम् इति द्वितीयान्तं स्यात् एवं रीत्या द्वितीया मा भूत् षष्ठी एव स्यात् तदर्थमेव सूत्रे कर्तरि इति ग्रहणं कर्तरि इति पदं स्वीकर्तव्यम् इदानीम् अग्रिमा या पंक्तिः विद्यते दीक्षितस्य अत्र योगः विभज्यते कृत्यानामिति उभय प्राप्तौ इति न इति च अनुवर्तते तेन नेतव्या व्रजंगावः कृष्णेन ततः कर्तरिवा उक्तो अर्थः इयं पंक्तिः अतीव विलक्षणा ये तो किं वक्तुम् इच्छति ग्रंथकारः अत्र अनया पंक्त्या किं प्रतिपादयितुम् इच्छति इति नैव स्पष्टः भवति यतो अत्र योगः विभज्यते किमर्थं योगः विभज्यते योग विभागस्य आवश्यकता किमर्थं जाता अथ च योग विभागं कृत्वा यः सूत्रार्थः सम्पादितः तस्य सूत्रार्थस्य इदानीं का आवश्यकता जाता अतः इयं पंक्तिः अतीव विलक्षणा अतीव च व्याख्यानम् अपेक्षते अतोऽहं क्रमेण अस्याः पंक्तेः व्याख्यानं करोमि तत्र पूर्वम् उदाहरणं स्वीकरोतु दीक्षितेन यद यदि दीक्षितेन यद उदाहरणं दत्तं यद कृष्णेन ब्रजं गावः नेतव्याः इदं वाक्यं वर्तते कृष्णेन ब्रजं गावः नेतव्याः भवन्तः जानन्त्येव यद निधातुः अकथितञ्च इति सूत्रे एषां षोडश धातूनां परिगणनं कृतं वर्तते तेषु षोडश धातुषु मध्ये निधातुः अपि पाठः विद्यते अतः निधातुः द्विकर्मकः द्विकर्मक धातूनां स्थले एकं कर्म प्रधानं कर्म भवति अपरञ्च अप्रधानं कर्म भवति तत्र कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण यस्य कर्म संज्ञा तत् प्रधान कर्म भवति अकथितञ्च इत्यनेन सूत्रेण यत्र कर्म संज्ञा तच्च अप्रधान कर्म भवति तत्र पूर्वम् अस्मिन् वाक्ये इदं चिन्तनीयं यत् प्रधान कर्म किमस्ति अप्रधान कर्म किमस्ति किमर्थम् एवं भूतम् उदाहरणं दत्तं वाक्यम् उदाहरणत्वेन प्रदर्शितं यच्च वाक्यं द्विकर्मक धातु स्थलीयं विद्यते तर्हि कृष्णेन ब्रजं गावः नेतव्याः नेतव्याः इत्यत्र बहुवचनान्तं विधे नी धातोः णीय प्रापणे इत्यस्मात् धातोः तव्यत् प्रत्यये कृते सति नेतव्याः इति वाक्य प्रयोगः भवति तो णीय प्रापणे इत्यस्मात् धातोः तव्यत् प्रत्यय कर्मणि तव्यत् प्रत्यय कृते सति नेतव्या नेतव्यं नेतव्यः नेतव्या इत्यादि भवति तत्र बहुवचनान्तं दत्तं नेतव्याः नेतव्याः यतः कर्मवाच्ये कर्मानुसारिणी क्रिया भवति एवं रीत्या नेतव्याः इत्यत्र बहुवचनान्तं विद्यते तस्य कर्म अस्ति गावः तो इदं तु सुनिश्चितं
यद गावः इति कर्म रीत्यैव बहुवचनान्तं प्रयुक्तं वर्तते, बहुवचनान्तत्वेन उच्चरितं वर्तते नेतव्याः इति। प्रधान कर्मणि आख्ये लादीनाहुः द्विकर्मणाम् अप्रधाने द्विहादीनाम् ण्यन्ते कर्तुश्च कर्मणः इति सिद्धान्तरीत्या प्रधान कर्मणि आख्ये लादीन आहुः द्विकर्मणाम् अप्रधाने दुहादीनाम् ण्यन्ते कर्तुश्च कर्मणः। तो प्रधान कर्मणि आख्ये लादीन आहुः द्विकर्मणाम् यत्र हि यह धातुः द्विकर्मकः तत्र लादीन आहुः प्रधान कर्मणि आख्ये तिङन्ते अप्रधाने दुहादीनाम् दुहादीनां धातूनां समभिव्यहारे अप्रधाने कर्मणि प्रत्ययः भवति। अप्रधाने दुहादीनां ण्यन्ते कर्तुश्च कर्मणः इति व्यवस्था। तर्हि यत्र अप्रधाने दुहादीनां दुहादि धातु समभिव्यहारे अप्रधाने कर्मणि एव प्रत्ययः, तर्हि यत्र गावः इति अप्रधानं कर्म तदरीत्यैव अत्र बहुवचनान्तम् आगतम्। एवं अत व्रजमिति प्रधान कर्म, व्रजमिति प्रधान कर्म व्रजम अवरुणद्धि गाम, उदाहरणमपि तत्र आगतं व्रिजम अवरुणद्धि गाम, तत्र गाम इति प्रधान कर्म विद्यते, व्रजम इति अप्रधान कर्म। किन्तु अप्रधाने दुहादीनां ण्यन्ते कर्तुश्च कर्म इति रीत्या अत्र अप्रधाने कर्मणि प्रत्ययः, तो गावः नेतव्याः व्रजमिति। अत्र हि णी धातुः णी धात्वर्थ क्रिया निरूपितं कर्तृत्वं कुत्र विद्यते? तो णी धात्वर्थ क्रिया निरूपितं कर्तृत्वं विद्यते कृष्ण पदार्थे। णी धात्वर्थ क्रिया निरूपितं कर्तृत्वं विद्यते कृष्ण पदार्थे। कर्मत्वञ्च अत्र द्वयम्, कृत्यानां कर्तरि कर्मत्वञ्च अत्र द्वयम्, एकं कर्म विद्यते व्रज, द्वितीयञ्च कर्म विद्यते गो इति। गो पदार्थ द्वितीयं कर्म विद्यते गो और एकंच कर्म विद्यते व्रज इति। तत्र कृत्यानां कर्तरि इति सूत्रे कृत्यानां कर्तरि इति सूत्रे इति सूत्रेण कर्तृकर्मणोः कृति इत्यनेन सूत्रेण यत्र कर्तरि षष्ठी प्राप्ता भवति तस्याः षष्ठ्याः निषेधः भवति। कर्मणि तु षष्ठी भवत्येव इति तेषां तात्पर्यम्। परञ्च तच्च कर्म अनुक्तं कर्म भवितव्यम्। यदि कर्म उक्तं विद्यते कर्म, तदा तत्र षष्ठ्याः तदा तत्र षष्ठी न भवति, उक्ते सति प्रथमैव भवति। भवतु अत्र च उक्तं कर्म विद्यते गो इति, गोरूपे कर्मणि यत् प्रत्ययः, उक्तं कर्म विद्यते गो इति, भवतु प्रथमा गावः नेतव्याः। किन्तु व्रजम इत्यत्र यत् कर्म विद्यते तच्च कर्म अनुक्तम्। न हि केन अस्मिन् वाक्ये कृष्णेन व्रजं गावः नेतव्याः इत्यस्मिन् वाक्ये व्रजरूपं यत् कर्म तच्च कर्म न केनापि प्रत्ययेन उक्तं विद्यते। तो यदि व्रजरूपं कर्म केनापि प्रत्ययेन उक्तं न विद्यते तर्हि अनुक्तं कर्म जातम्। अनुक्तं कर्म यदा जातं तदा अत्र कथं न कर्तृकर्मणोः कृति इत्यनेन सूत्रेण षष्ठी विभक्ति कथं न भवति इति पूर्वपक्षः वर्तते। यतोहि पुनः कथयामि, कर्तृकर्मणोः कृति इत्यनेन सूत्रेण प्राप्तायाः षष्ठी विभक्तेः निषेधः भवति कर्त्यानां कर्तरिव इत्यनेन सूत्रेण, मन विकल्पेन षष्ठी भवति कर्त्यानां कर्तरिव। विषयता उभयोः ऐक्यमेव भवितव्या।
एका एव विषयता। यतो हि यत्र कर्तृकर्मणोः कृति इत्यनेन सूत्रेण प्राप्ता भवति तस्यैव तस्याः एव षष्ठी विभक्तेः विकल्पेन विकल्पेन बोधं कारयति अथवा विकल्पेन विधानं करोति कृत्यानां कर्तरि वा। किंतु कर्तरि पदस्य तो प्रयोजनम् उपात्तं यद कर्मणि षष्ठी नित्यैव भवति, कर्मणि षष्ठी विकल्पा न भवति इति फलमेव विद्यते कर्तरि इति पदस्य। तदानीन्तन काले उदाहरणमपि दत्तं यथा प्रतिपादितम् एव गेयो माणवकः साम्नां। तदानीन्तन काले एव प्रश्नः जातः मनसि यद् भो अनुक्ते कर्तरि कर्मणि च षष्ठी भवति यदि कर्तृकर्मणोः कृति इत्यनेन सूत्रेण, तदा यत्र धातुः द्विकर्मकः तत्र हि एकं कर्म तु उक्तं भविष्यति किंतु एकं कर्म अनुक्तम एव भविष्यति। यथा प्रकृते कृष्णेन व्रजं गावः नेतव्याः इति वाक्ये गोरूपं यत् कर्म तच्च कर्म उक्तं विद्यते यत् प्रत्ययेन, किंतु व्रजरूपं यत् कर्म व्रजनिष्ठं यत् कर्मत्वं तच्च कर्मत्वं नोक्तं न केनापि प्रत्ययेन तन्निष्ठं कर्मत्वं कथितम्। अतः अनुक्तं कर्म विद्यते। तो यदि अनुक्तं कर्म विद्यते तो यथा गेयः यथा माणवकः सामनाम गेयः इत्यत्र माणवकः सामनाम गेयः इत्यत्र सामननिष्ठं यत् कर्मत्वं तच्च कर्मत्वं यथा अनुक्तम् अस्ति, अनुक्ते कर्मणि तत्र षष्ठी विभक्तिः भवति, तदवत् अत्र व्रजनिष्ठं यत् कर्मत्वं तच्च कर्मत्वं न केनापि प्रत्ययेन कथितं वर्तते, अतः अनुक्तम्। अतो अत्र अनुक्ते कर्मणि अत्र षष्ठी कथं न भवति, अवश्यमेव अत्र षष्ठी विभक्तिः भवितव्या इति प्रश्नं मनसि निधाय एकं वार्तिकं विद्यते। एकं वार्तिकं विद्यते अस्मिन् सूत्रे यद् उभय प्राप्तौ कृत्ये षष्ठ्याः प्रतिषेधो वक्तव्यः। इदमस्ति वार्तिकम्। अस्मिन् सूत्रे इदं वार्तिकं विद्यते यद् उभय प्राप्तौ कृत्ये षष्ठ्याः प्रतिषेधो वक्तव्यः। कृत्ये कृत प्रत्यय सति उभय प्राप्तौ अर्थात कर्तरि कर्मणि षष्ठी यदा उभय प्राप्त कर्तरि कर्मणि उभयत्र यत्र यदा षष्ठी प्राप्ता भवति तस्याः षष्ठ्याः निषेधः प्रतिषेधः वक्तव्यः। उभय प्राप्तौ कर्मणि उभय प्राप्तौ कृत्ये षष्ठ्याः प्रतिषेधो वक्तव्यः। उदाहरणमपि दत्तं वार्तिककृता कृष्टव्या ग्रामं शाखा देवदत्तेन ग्रामं अजा देवदत्तेन ग्रामं अजा नेतव्या। देवदत्तेन ग्रामं अजा नेतव्या। अजा अजा तत्र अप्रधान कर्म, तो अप्रधाने कर्मणि प्रत्यय जाता तो ग्रामं अजा नेतव्या। अत्र ग्राम रूपम यत् कर्म ग्रामनिष्ठम यत् कर्मत्वं तत्र षष्ठी मा भूत् एतदर्थमेव वार्तिकारेण वार्तिकं कथितम् उभय प्राप्तौ कृत्ये षष्ठ्याः प्रतिषेधो वक्तव्यः। तस्य वार्तिकस्य प्रत्याख्यानं कृतं भगवता भाष्यकारेण योग विभागेन। तस्य वार्तिकस्य प्रत्याख्यानं कृतं भगवता भाष्यकारेण योग विभागेन। तच्च सच योग विभागः एवं रीत्या प्रदर्शितः वर्तते यद कृत्यानाम् कृत्यानां कर्तरि वा इत्यत्र योग विभागः स्वयमेव प्रदर्शितः ग्रंथकारेण। कृत्यानाम् इत्येको योगः, कर्तरि वा इति द्वितीयः योगः। वार्तिकस्य किम फलम्
इति फलं मया प्रतिपादितम्। तस्य वार्तिकस्य प्रत्याख्यानाय एव भाष्यकारेण योग विभागः कृतः। योग विभागं कृत्वा वार्तिकस्य प्रत्याख्यानं कृतम्। तदेव प्रदर्शयति ग्रंथकारः संक्षेपेण यद कृत्यानाम इति अत्र योगः विभज्यते। अत्र अस्मिन् सूत्रे कृत्यानां कर्तरिव इत्यस्मिन् सूत्रे योगः विभज्यते, योग विभागः क्रियते। योग विभागे सति सूत्रस्य स्वरूपं किं भविष्यति? तो कृत्यानाम् इत्येको योगः, कर्तरिव इति द्वितीयो योगः। कृत्यानाम् इत्यस्मिन् योगे उभय प्राप्तौ कर्मणि न उभय प्राप्तौ इति न इति च अनुवर्तते। उभय प्राप्तौ इत्यस्य अनुवृत्तिः न इत्यस्य च अनुवृत्तिः। तो कृत्यानाम् इत्यस्मिन् योगे यदा उभय प्राप्तौ इत्यस्य अनुवृत्तिः क्रियते न इति पदस्य च अनुवृत्तिः क्रियते तदा सूत्रस्य स्वरूपं किं भविष्यति? यद कृत्यानां प्रयोगे उभय प्राप्तौ न किं न भवति? षष्ठी न भवति। तो उभय प्राप्तौ षष्ठी न भवति। तो यत्र उभय प्राप्तौ षष्ठी न भवति एवं सति तो उभय प्राप्तौ षष्ठी न भवति यदा अयम् अर्थः स्वीक्रियते तदा कृष्णेन व्रजंगावः नेतव्याः इत्यत्र कृत्यानां प्रयोगे अर्थात कृत प्रत्ययस्य या प्रकृतिः प्रकृतिभूतः धातुः तद्धात्वर्थ क्रिया निरूपितं यद कर्मत्वं तस्मिन् कर्मणि प्राप्ता या षष्ठी तस्याः षष्ठी विभक्तेः विधानं न भवति, निषेधः भवति। एवं सति कृष्णेन व्रजंगावः नेतव्याः इत्यत्र प्राप्तायाः षष्ठी विभक्तेः निषेधः भविष्यति कृत्यानाम् इति योगेन। अतः उभय प्राप्तौ कृत्यानाम् उभय प्राप्तौ कृत्ये प्रतिषेधः वक्तव्यः, अस्य वार्तिकस्य आवश्यकता नास्ति। तो एतद् वार्तिक प्रत्याख्यानाय भगवता भाष्यकारेण यः योग विभागः प्रदर्शितः सः योग विभागः एव दीक्षितेन संक्षेपतः अत्र प्रदर्शितः। इदमेव तात्पर्यं विद्यते अस्याः पंक्तेः। अत्र योगः विभज्यते कृत्यानाम् इत्येकः योगः उभय कृत्यानाम् इत्यस्मिन् योगे उभय प्राप्तौ इति सूत्रस्य न इति च अनुवर्तते। तर्हि सूत्रार्थः किं भविष्यति? यद् उभय प्राप्त कृत्यानां प्रयोगे उभय प्राप्तौ न भवति। यतः अभाव विशेषित प्रतियोगी ज्ञाने प्रतियोगी विशेषित अभाव ज्ञाने प्रतियोगी ज्ञान से कारणता भवति। तो न भवति, किं न भवति? षष्ठी न भवति। तो अत्र षष्ठी कुत्र षष्ठी प्राप्ता? तो अत्र षष्ठी प्राप्ता व्रजपदेन व्रजपदात् अथ च षष्ठी प्राप्ता कृष्णपदात्। तो कृष्णपदात् अत्र षष्ठी न भविष्यति। तर्हि तृतीया अत्र भविष्यति, तृतीया अत्र जायते। अतः कृष्णेन व्रजंगावः नेतव्याः इति प्रयोगस्य अर्थः तदेव कथयति उक्तो अर्थः। ततः कर्तरिव उक्तो अर्थः। ततः कर्तरिव उक्तः अर्थः इत्यस्य किं तात्पर्यम्? अर्थात कर्तरिव इत्यत्र कर्तरिव यः द्वितीयः योगः तस्य द्वितीयस्य योगस्य यः अर्थः उक्तः सः उक्तः अर्थः एव भविष्यति। इदानीम् अग्रिमम् अनुशासनम् आगच्छति तुल्यार्थैः अतुलोपमाभ्यां तृतीयान्नतरस्याम्। प्रायः इयं चर्चा प्रचलति यद स्वमरूपं शब्दस्या शब्द संज्ञा इति सूत्रस्य व्याकरण शास्त्रीय संज्ञां विहाय यत्र कुत्रापि पदमुच्चरितं वर्तते तच्च पदं स्वस्वरूपस्य बोधकं भवति। इदानीं यदि स्वरूपबोधकत्वेन सूत्रे उच्चरितं पदं न विवक्षितं भवति चेत् तत्र
कश्चन उपायः कर्तव्यः। सर्वत्र हरते धृतनाशयो पशौ अत्र कथम न स्वरूपम शब्दस्य शब्द संज्ञा इस सूत्र से प्रवृत्ति एवमेव तस्यापत्यम कथम न स्वरूपम शब्दस्य शब्द संज्ञा इति सूत्र से प्रवृत्ति एवमेव प्रायः कृदंत सूत्रेषु एषां सूत्राणां पाठः कृत्यधिकारे वर्तते एषां च सूत्राणां पाठः तद्धिताधिकारे विद्यते। तेषु तेषु सूत्रेषु समरूपमिति सूत्रस्य प्रवृत्ति कथं न भवति संज्ञायाः अभावसत्त्वेपि अवश्यमेव कश्चन उपायः कर्तव्यः भवति। अहम् एतदर्थम् एव अमुं प्रसंगम् उपस्थापयामि यद् यस्य सूत्रस्य व्याख्यानम् इदानीं कर्तव्यमस्ति तस्मिन् सूत्रे अस्य सूत्रस्य प्रसंगः वर्तते। तर्हि भवतु तो सूत्रमस्ति तुल्यार्थैः अतुलोपमाभ्यां तृतीयान्नतरस्यां। तुल्यार्थैः तुल्यः सदृशः अर्थः या सदृशादिः अर्थः यस्य सः तुल्यार्थः तैः तुल्यार्थैः। तुल्यः सदृशादिः अर्थः यस्य सः तुल्यार्थः तैः तुल्यार्थैः। अतुलोपमाभ्यां तुला च उपमा च इति तुलोपमे न तुलोपमे इति अतुलोपमे तयोः ताभ्याम अतुलोपमाभ्याम। अर्थात तुला शब्दः अपि सादृश्यार्थकः अथ च उपमा शब्दः अपि सादृश्यार्थकः। तो तुला शब्दः अपि सादृश्यार्थकः उपमा शब्दः अपि सादृश्यार्थकः। उपमा शब्द समभिव्याहारे षष्ठी विभक्ति न भवति। तुला शब्द समभिव्याहारे तुला पदार्थ प्रतियोगी वाचकम यत् प्रातिपदिकम तस्मात् प्रातिपदिकात् षष्ठी विभक्ति न भवति। उपमा पदार्थे उपमा पदजन्यः यः अर्थः तदर्थ प्रतियोगी वाचकम यत् प्रातिपदिकम तस्मात् प्रातिपदिकादपि षष्ठी विभक्ति न भवति इति निषेधः वर्तते अतुलोपमाभ्यां। तृतीया अन्नतरस्यां तृतीया भवति अथ च अन्नतरस्यां विकल्पेन अर्थ षष्ठी भवति। तो तुल्यार्थैः शब्दाभ्याम योगे या तुला शब्दं विहाय उपमा शब्दं च विहाय तुल्यार्थैः शब्दैः समभिव्याहारे प्रयोगे शब्दे वाक्ये उच्चारणे सति प्रयोगे च सति तृतीया विभक्ति भवति। तृतीयायाः अभावे प्रकरणवशात् षष्ठी विभक्ति भवति। तो एवं सति अर्थः इदमेव अर्थः एवं भूतः एव स्वीकर्तव्यः तुल्यार्थैः शब्दैः योगे तृतीया विभक्तिः भवति। अन्नतरस्यां तदभावे पक्षे षष्ठी विभक्तिः भवति। तुलोपमा शब्दौ वर्जयित्वा शेषे विषये तृतीया विधानात् तया मुक्ते षष्ठी विभक्तिः एव। इदानीं तो तुल्यार्थैः सूत्रे अस्मिन् तुल्यार्थैः तुल्यः अर्थः तुल्यः सदृशः अर्थः इति तुल्यार्थः अर्थपदस्य उपादानं किमर्थं कृतम्। अर्थ इदानीं विचारणीयं यदर्थपदस्य उपादानं किमर्थं कृतम्। तो केनचित् कथितं यद् अर्थपदस्य उपादानं स्वमरूपं शब्दस्य शब्दसंज्ञा इति सूत्रनिवृत्त्यर्थम्। अर्थपदस्य उपादानम् एतदर्थमेव कृतं यत् स्वमरूपं शब्दस्य शब्दसंज्ञा यदि सूत्रे अत्र अर्थपदस्य उपादानं न स्यात् तदा तुल्यशब्दस्य शब्दशास्त्रीय संज्ञाभावात् स्वमरूपं शब्दस्य शब्दसंज्ञा इति सूत्रस्य प्रवृत्ति संभवे तुल्य शब्द समभिव्याहारे एव षष्ठी विभक्ति स्यात्। सदृश शब्द समभिव्याहारे षष्ठी विभक्ति न स्यात्। सम शब्द समभिव्याहारे वा
षष्ठी विभक्ति न स्यात्। किंतु यथा तुल्य शब्द समभिव्याहारे या तुल्य शब्द से वाक्य प्रयोगे यथा षष्ठी भवति तथा सदृश शब्द से सम शब्द से वाक्य प्रयोगे सति षष्ठी तृतीया विभक्ति भवति। अतः यदि अर्थग्रहणं न स्यात् तदा समरूपं शब्दस्य शब्द संज्ञा इति सूत्रस्य प्रवृत्तौ सत्यां तुल्य शब्दस्य समभिव्याहारे एव षष्ठी स्यात् तन्माभूत एतदर्थं सूत्रे अर्थग्रहणम् इति केनचित् उक्तम्। पर किंतु अन्येन केनचित् कथितं नहि भो स्वमरूपं शब्दस्य शब्द संज्ञा इति सूत्र निवृत्त्यर्थं सूत्र प्रवृत्त्यभाव बोधनार्थं सूत्रे अर्थग्रहणं नास्ति। तुल्यैः इति तृतीय यदि अर्थग्रहणं न क्रियते तर्हि किं कस्य पदस्य उच्चारणं स्यात् तृतीयान्तस्य तुल्यैः इत्यस्य। तो तृतीयान्त उच्चारण सामर्थ्यादेव तृतीयान्त उच्चारण सामर्थ्यादेव स्वमरूपं शब्दस्य शब्द संज्ञा इति सूत्रस्य निवृत्तिः स्यात् सूत्रे अर्थग्रहणं व्यर्थं सति। तर्हि किमर्थं तर्हि एतदर्थम अर्थग्रहणस्य उपयोगिता स्वीकर्तव्या यद पदांतर निरपेक्षया ए तुल्यार्थताम आहुः तेषां प्रयोगे एव षष्ठी। श्रूयताम्। पदांतर निरपेक्षया ए तुल्यार्थताम आहुः अर्थात एवं भूतानि पदानि सन्ति यानि पदानि पदान्तरस्य समभिव्याहारं नैव अपेक्षन्ते तादृशानां तुल्यार्थक शब्दानां प्रयोगे एव तृतीया विभक्तिः भवति। यथा बहुधा बहुभिः श्रुतं गौः सदृश गौरिव गवयः गौः इव गवयः इव शब्दस्यापि अर्थः सादृश्यं भवति। इव शब्दः अपि तुल्यार्थकः चंद्रयुमुखम् इत्यत्र तुल्यार्थकः सादृश्यार्थकः वर्तते। लेकिन किंतु गौरीव गवयः इत्यत्र तो षष्ठी विभक्तिः न जाता। तत्र कारणम् इदमस्ति इव शब्दस्य अर्थः भवति सादृश्यं किंतु स्वातंत्रेण इव शब्दः सादृश्यार्थकः नास्ति। पदांतर समभिव्याहारे एव इव शब्दस्य सादृश्यार्थकता यतो हि अस्मन्नये इव शब्दः निपाताः अस्मन्नये द्योतकाः भवन्ति। कारणं किमस्ति अस्मन्नये इव शब्दः निपाताः द्योतकाः भवन्ति। तो निपाताः द्योतकाः भवन्ति यदा स्वीक्रियते तदा तत्रैव द्योतकस्य द्योतकता तत्रैव भवति यदा कस्यचित् पदस्य समभिव्याहारः भवति। यदि पदस्य समभिव्याहारः न भवति चेत् पदस्य यदि समभिव्याहारः न भवति तदा तत्पदे द्योतकता एव न भवति। द्योतकता तदैव यदा पदान्तरस्य समभिव्याहारः भवतु च शब्दस्य समुच्चय भवतु च शब्दः समुच्चय रूपार्थ द्योतकः। किंतु यदा यावत् कालं धव शब्देन सह धव शब्दस्य समभिव्याहारः न भविष्यति च शब्देन सह तावत् च शब्दः समभिव्याहार रूपम् अर्थम् असमभिव्याहार रूपस्य अर्थस्य द्योतनं नैव करिष्यति। मात्र च शब्दस्य प्रयोगात् न हि कुत्रापि स्वातंत्र रूपेण च शब्दस्य प्रयोगे न हि कुत्रापि समुच्चय रूपस्य अर्थस्य बोधः भवति। किंतु यदा घटेन सह पटेन सह धवेन सह धवपदेन सह च शब्दस्य समभिव्याहारः क्रियते तदा समुच्चय रूपार्थस्य द्योतकः भवति।
एवमेव इव शब्दः निपातः निपाताः द्योतकाः निपाता नाम द्योतकत्वेन तदा एव तेषां द्योतकता भविष्यति यदा केस पदान्तरेण सह तेषां समभिव्याहारः। तो गौरिव गवयः इत्यत्र इव शब्दः सादृश्य रूपार्थस्य द्योतकः कदा यदा गो पदार्थेन सह तस्य समभिव्याहारः भवति। तो सादृश्य रूपार्थस्य द्योतकता कदा आगच्छति इव शब्दे यदा गो शब्देन सह समभिव्याहारः। अतः इवार्थ सादृश्यं पदान्तरम अपेक्षते। इवार्थ सादृश्यं पदान्तरम अपेक्षते। तो एषां पदानां यानि पदानि पदान्तरम अपेक्षन्ते एवं भूतानां सदृश रूपार्थवाचकानां पदानां समभिव्याहारे वाक्य प्रयोगे षष्ठी विभक्ति न भवति। इदमेव ध्वनयितुं सूत्रे अर्थग्रहणम् अर्थात पदांतर निरपेक्षया ए तुल्यार्थताम आहुः। ए पदांतर निरपेक्षया तुल्यार्थताम आहुः तेषाम् एव पदानां ग्रहणं स्यात् एतदर्थम एव अस्मिन् सूत्रे अर्थग्रहणम्। एवं सति गौरिव गवयः इत्यादि स्थले षष्ठी विभक्तिः नैव भवति न वा भविष्यति। अतः स्वरूप निवृत्त्यर्थम अर्थग्रहणं न भवति। स्वरूप निवृत्त्यर्थम अर्थग्रहणं नास्ति। स्वरूप निवृत्तिस्तु बहुवचन निर्देशादेव संभवति। तर्हि इदानीं दीक्षितः अर्थं कथयति तुल्यार्थैः योगे तृतीया वा स्यात् पक्षे षष्ठी तुल्यपदेन यतः समरूपं शब्दस्य शब्द संज्ञा इति सूत्रस्य प्रवृत्तिः बहुवचन निर्देशात् न भवति यत्र अतएव कथितं तुल्यः सदृशः समो वा। तुल्यः सूत्रे तुल्य पदस्य उपादानम् किंतु तुल्य शब्द समानार्थकः तुल्य शब्दस्य पर्यायवाचकः शब्दः दीक्षितेन उपात्तः ग्रन्थे वृत्तौ सदृशः समः इत्यनेन किं बोधयति। त इत्यनेन इदमेव बोधयति आचार्यः यदत्र समरूपं शब्दस्य शब्द संज्ञा इति सूत्रस्य प्रवृत्तिः न भवति। तो सूत्रस्य प्रवृत्तिः न भवति तो समरूपं शब्दस्य शब्द संज्ञा इति सूत्रस्य प्रवृत्ति अभाव बोधकं कथं न भवति। तो बहुवचन निर्देशात्। तो यदि बहुवचन तुल्यैः इति बहुवचन निर्देशादेव स्वरूप सूत्रस्य निवृत्ति संभवे अर्थग्रहणं व्यर्थं तद्ग्रहण सामर्थ्यात् इयं कल्पना अवश्यमेव कर्तव्या लक्ष्यं दृष्ट्वा यत् पदांतर निरपेक्षया ए तुल्यार्थताम् आहुः तेषाम् एव ग्रहणं स्यात् एतदर्थमेव सूत्रे अर्थग्रहणम्। तर्हि उदाहरणं दत्तं कृष्णेन कृष्णस्य वा समः तुल्यः सदृशः अतुलोपमाभ्यां किम् अर्थात यत्र तुला शब्दः विद्यते तुला शब्दः अपि सदृश रूपार्थ बोधकः एव अथ च उपमा शब्दः अपि सदृश रूपार्थ बोधकः एव तत्र षष्ठी मा भूत् तृतीया मा भूत् षष्ठी एव स्यात् एतदर्थमेव अतुलोपमाभ्याम् इति निषेधः प्रतिषेधः कृतः। अतः उदाहरणं दत्तं कृष्णस्य नास्ति तुला उपमा कृष्णस्य सदृशः नास्ति अन्यः कश्चन कृष्ण सदृशः नास्ति न वा कृष्णेन सह कस्यचिद् उपमा अपि भवितुम् अर्हति इति एतस्य तात्पर्यम्। अत्र तृतीया विभक्तिः न भवति। अग्रिमम् अनुशासनं चतुर्थी चाशिष्य आयुष मद्र भद्र कुशल सुखार्थ हितैः। तो चतुर्थी चाशिष्य एतदर्थैः योगे चतुर्थी वा स्यात् पक्षे षष्ठी आशिषि अर्थात आशीर्वादार्थे
आशीर्वादार्थे अनेन सूत्रेण चतुर्थी विभक्ति विधीयते, पक्षे च षष्ठी विभक्ति विधीयते। कुत्र? तो आयुष्य, मद्र, भद्र, कुशल, सुख अत्रापि अर्थ ग्रहण कृतम, सुखार्थ। अर्थात आयुष्य शब्द समान चतुर्थी चाशिष आयुष्य शब्द समानार्थक, भद्र मद्र शब्द समानार्थक, भद्र शब्द समानार्थक, कुशल शब्द समानार्थक, सुख शब्द समानार्थक, समानार्थका ये शब्दाः तेषां शब्दानां यदि वाक्ये प्रयोगे भवति तदा अथ च आशीर्वाद रूपार्थस्य प्रतीतिः तदा चतुर्थी विभक्तिः भवति, पक्षे च षष्ठी विभक्तिः भवति। एतदर्थैः योगे च चतुर्थी वास्यात् पक्षे षष्ठी आशिषीति आशीर्वादार्थे। उदाहरणं ददाति। चिरंजीवितं आयुष्यं चिरंजीवितं, आयुष शब्द समानार्थकः चिरंजीवितम् इति, अतः कृष्ण शब्द कृष्णस्य आयुष्यं चिरंजीवितं कृष्णाय वा आयुष्यं चिरंजीवितं वा भूयात्। अत्र हि भूयात् इति पदे चिरंजीवितं भूयात्, आयुष्यं भूयात्, कृष्णस्य आयुष्यं भूयात्, कृष्णाय आयुष्यं भूयात्। अत्र आशीर्वाद रूपार्थस्य प्रतीतिर्जायते। अतः तदन्वयी तदर्थान्वयी यः कृष्ण पदम तत्र चतुर्थी अपि भवति षष्ठी अपि भवति। एवं मद्रम भद्रम कुशलम निरामयम सुखम सम अर्थः। इदानीं उदाहरणम् एव मात्र ददाति। मद्रम भद्रम कुशलम, भद्रम इत्यस्य कुशलम तत्समानार्थका निरामयम सुखम सम इति। एतत् सर्वं पदं समानार्थकम्। एवं सति एतेषां समभिव्यहारेपि कृष्ण पदार्थ यदि यस्य पदार्थस्य अन्वयः तस्मिन् तत्र चतुर्थी विकल्पेन चतुर्थी तदभाव पक्षे च षष्ठी विभक्तिः भवति। हितं वा भूयात्। आशिषीति किं? यदि आशीर्वादार्थः न विद्यते चेत् अन्यः कश्चन अर्थः विद्यते तदा षष्ठी तदा विकल्पेन चतुर्थी विभक्ति न भवति। देवदत्तस्य आयुष्यम् अस्ति, अत्र आशीर्वादार्थः नैव प्रतीयते। व्याख्यानात् सर्वत्र अर्थग्रहणं न हि मात्र सुख शब्देन अर्थग्रहणम्। अत्र हि आयुष्य इत्यतः आरभ्य सुख पर्यन्तं द्वन्द्व समासं कृत्वा द्वन्द्वान्ते श्रूयमाणं यत् अर्थपदं तस्य अर्थपदस्य प्रत्येकेन सह अन्वयं कृत्वा अर्थः सम्पादनीयः। यद् मद्र समानार्थकः भद्र समानार्थकः स्वयं भद्र शब्द समभिव्यहारेपि चतुर्थी अथ च षष्ठी अपि च भद्र शब्द समानार्थकेपि षष्ठी तदेव कथयति व्याख्यानात् सर्वत्र अर्थग्रहणम्। मद्रभद्रयोः पर्यायत्वात् अन्यतरो न पठनीयः। इदानीं भद्र शब्दः मद्र शब्दः पर्यायत्वात् पर्यायवाचकः। मद्र शब्दस्य यः अर्थः भद्र शब्दस्य यः अर्थः एवं सति एकस्य उपादाने संभवे अन्यतरस्य उपादानं नैव समीचीनं प्रतिभाति। अतः कस्यचित् एकस्य पदस्य स्वेच्छया एवं कश्चन आग्रह एवं भूतः कश्चन आग्रहः नास्ति यद् मद्रपदस्य उपादानं कर्तव्यं भद्रपदस्य न कर्तव्यम्, अथवा भद्रपदस्य उपादानं कर्तव्यं मद्रपदस्य उपादानं न कर्तव्यम् इति कश्चन आग्रहः नास्ति। किन्तु स्वेच्छया कस्यचित् एकस्य उपादानं नैव कर्तव्यम्। एवं सति एवं रीत्या अद्य षष्ठीकारक प्रकरणं समाप्तं। श्वः भगवत् कृपया अहं सप्तमी कारकस्य अध्यापनं कारयिष्यामि। अस्मिन् गणे ये आचार्याः संयुक्ताः सन्ति ये मां शृण्वन्ति, अहं समेषाम् आचार्याणां विदुषां हृदयेन
कार्तज्ञं बिभर्मि हृदयेन साधुवादान् वितरामि अधजा भगवन्तं महाकालं प्रणम्य भगवन्तं विश्वनाथं च प्रणम्य अन्नपूर्णाञ्च नमस्कृत्य विरमामि वर्धतां वर्धतां वर्धताम् इदं शास्त्रम्।